श्रीमद अक्कलकोट स्वामी समर्थ अथर्व शीर्षम श्री गणेशाय नमः. श्रीमद परमहंस परिव्राजकाचार्य अक्कलकोट स्वामी समर्थाय नमः. ध्यानम ध्याये शांतं प्रशांतं कमलसुनयनं योगिराज दयालुं देवमुद्रासनस्थं विमलतनुयुतं मन्दहास्य कृपालुं सद्यो योध्यात्मात्रो हरति च सकला पापजालो घराशिन् भक्तानां हन्निवासो जयति सविधयत् केवलानन्दकन्दं श्रीमत्स्वामी समर्थ अथर्व शीर्ष प्रारंभ्यते. हरि ओम. ओम नमः श्री स्वामी समर्थाय परमहंस दिव्य रूपधारिणे. ओम नमः प्रत्यक्षं दत्तात्रय आत्मने. ओम नमः श्रीपाद श्रीवल्लभ अवतारधारिणे. ओम नमः श्रीमन्नरसिंह सरस्वत्यै अवतारधारिणे. ओम नमः गाणगापूर दीनानाथ क्षेत्र निवासिने. ओम नमः अंबिका नगरे अवतारिणे. ओम नमः कर्दली वनवासिने. ओम नमो अवधूताय स्वेच्छाचारिणे. ओम नमः आजानुबाहवे. ओम नमो अयोनि संभवे. ओम नमः कैवल्यानंद सच्चिदानंद स्वरूपिणे. त्वं परं तत्त्वमयः. ओम तत्त्वमस्यादि महावाक्यै संबोधितः. त्वं पृथ्वीव्यादि पञ्चमहाभूतस्वरूपः. त्वम् अष्टधा प्रकृतिपुरुषात्मकः. त्वं मूलाधार विषटचक्रस्थित दैवतात्मकः. त्वं चराचर साक्षी. त्वं ज्ञानमयो विज्ञानमयः. त्वं पूर्णानन्दमयोऽसि. त्वं ब्रह्मज्ञै सम्पूजितः. त्वं प्रत्यक्षं कैवल्यमसि. त्वं प्रत्यक्षं ब्रह्मासि. सर्वं जगदिदं तत्त्वो जायते. सर्वं जगदिदं त्वयि विद्यते. सर्वं जगदिदं त्वयि लीयते. त्वाम् अहं ध्यायामि नित्यं. प्राच्यां पाहि प्रतीच्यां पाहि दक्षिणास्यां पाहि उत्तरास्यां पाहि ऊर्ध्वतां पाहि अधस्त्वां पाहि सर्वतः पाहि पाहि माम भयभस्त्राहि संसार महाभयामुह उद्धरोद्धर शरणोगत अस्मिन् त्वाम्. ओम दत्तात्रयाय विद्महे ओम परमहंसाय धीमहि ओम तन्नः स्वामी प्रचोदयात्. अजानुबाहुं गौरांगं दिव्यकोपेन धारिणं तुलसी बिल्व पुष्पादि अष्टगंधै सुपूजितं भक्तोद्वारे ब्रीदं च स्मरणे भक्ततारकं ध्यायामि हृदयाकाशे सच्चिदानंद रूपिणीम्. ओम श्री स्वामी समर्थ इति महामंत्र महाभय विनाशकः नादानुसंधाने स्वामी तिज्जत्वा पापजालं प्रणश्यन्ति सस्वरूप संधाने स्वामी तिज्जत्वा सच्चिदानंद प्राप्नोति आत्मसाक्षात्कारो भवति. नमाम्यहं दिव्यरूपं जगदानन्ददायकं महायोगेश्वरं वन्दे ब्रह्मा विष्णु महेश्वरं शक्तिं गणपतिं चैव सर्वदेवमयं भजेत्. कृपालुं भक्तवरदं वन्दे अहं सर्वसाक्षिणम्. ओम शांति शांति शांतिः सुशांतिर्भवतु. ओम अवधूत चिंतन दत्त रूपिणे श्री स्वामी समर्थार्पणमस्तु. सर्वे पापि सुखिनः सन्तु. सर्वे सन्तु निरामयाः. सर्वे भद्राणि पश्यन्तु. कश्चित् ज्ञानी मा भवेत्.